श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं सर्गं 19 एकोनविंशः सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेहीं रावणं राक्षसाधिपं प्रावेपदवरारोहा प्रवादे कदलीयता आच्छाद्योदरमूरुभ्यां बाहुभ्यां च पयोदरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीता दुःखार्तां नावं सन्नामिवार्णने असंवृतायामासीनां धरण्यां संशितव्रतां चिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डलचित्राङ्गीं मण्डनार्हाम् अमण्डितां मृणालीपङ्गदिग्देव विबाधि च न विबाधि च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तम् अपश्यन्तीं रामां राममनुव्रतां वेष्टमानां तथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जाताम् आचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले अपूतेनापवादेन कीर्तिं निपतितामिव आम्नायानामयोखेन विद्यां प्रशिथिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां पूजामिव परीक्षीणाम् आशां प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजाम् अपहृतामिव पद्मिनीमिव विध्वस्तां हतशूरां समूमिव प्रभामिव तमोध्वस्ताम् उपक्षीणामिवापकाम् वेदीमिव परामृष्टां शान्तामग्निशिखामिव पौर्णमासीमिव निशां राहुक्रस्तेन्दुमण्डलाम् उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टाम् आकुलां पद्मिनीमिव पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परयामृजयाहीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृतां गृहीतामालितां स्तम्भे यूतपेन विनाकृतां निःश्वसन्तीं सुदुष्कार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानाम् अयत्नतः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां दीनाम् अल्पाहारां तपोदनाम् अयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम्
23rd श्लोका मोक्षाब्धिरागं समीक्षमानां रुदतीमनिन्दितां सुपक्ष्मदाम्रायत शुक्ललोचनाम् अनुव्रतां रामम् अतीव मैथिलीं प्रालोभयामास वदाय रावणः इति श्रीमद् रामायणे सुन्दरकाण्डे 19 सर्गः। सर्गं 20 विंशः सर्गः सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः मां दृष्ट्वा नागनासोरु कूहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि कामये त्वां विशालाक्षी बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह केचिन्मनुष्या वा राक्षसाः कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तः समुद्दितं स्वधर्मो रक्षसां भीरु सर्वदैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमद्य वा एवं चैततकामां तु न त्वां स्प्रक्ष्यामि मैथिली कामं कामः शरीरे मे यथा कामं प्रवर्ततां देवि नेह भयं कार्यं मयि विश्वसि हि प्रिये प्रणयस्व च तत्तेन मैवं भूषोगलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम् हस्तानेऽप्युपवासश्च नैतान्यौपायिकानि ते विचित्राणि च माल्यानि चन्दनान्यकुरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पानानि शयनान्यासनानि च गीतं नृत्तं च वाद्यं च लभ मां प्राप्य मैथिली स्त्रीरत्नमसि वैवम्बुः गुरुगात्रेषु भूषणं मां प्राप्य हि कथं नु स्यास्त्वमनार्हं सुविग्रहे इदं ते चारु सञ्जाते यौवनं व्यतिवर्तते यततीतं पुनर्नैति स्रोतः शीघ्रम् अपामिव त्वां कृत्वोपरदो मन्ये रूपकर्ता स विश्वसृक् न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने त्वां समासाद्य वैदेही रूपयौवनशालिनीं कः पुमान् अधिवर्तेत साक्षादपि पितामहः यद्यत् पश्यामि ते गात्रं शीतांशु सदृशासने तस्मिंस्तस्मिन् मृदुश्रोणी चक्षुर्मम निबध्यते भव मैथिली भार्या मे मोहमेनं विसर्जय बह्वीनाम् उत्तमश्रीणाम् आहृतानमिदस्ततः सर्वासामेव भद्रं ते ममाग्रमहिषी भव लोकेभ्यो यानि रत्नानि सम्प्रमत्याहृतानि मे तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे सुमहत् वीर्यं
अप्रतित्वन्तमाहवे असकृत्संयुगे भग्ना मया विमृतितध्वजाः अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छमां क्रियतामद्य प्रतिकर्म तवोत्तमम् सप्रभान्यवसज्यन्तां तवाङ्गे भूषणानि च साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मणा प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने पुंक्ष्वभोगान् यथा कामं पिबभीरुरमस्व च यदेष्टं च प्रयच्छ त्वं पृथिवीं वादनानि च ललस्व मयि विस्रब्धा दृष्टमान्यापयस्व च मत्प्रभावाल्ललन्त्याश्च ललन्तां बान्धवास्तव रुद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे चिरवाससा निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः प्रतिस्तण्डिलशायी च शङ्गे जीवति वानवा न हि वैदेही रामस्त्वां द्रष्टुं वाप्युपलप्स्यते पुरोबलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुकीर्तिम् इन्द्रहस्तगतामिव चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरु सुपर्णः पन्नगं यथा क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः यावन्त्यो मम सर्वासाम् ऐश्वर्यं गुरुजानकी मम ह्यसितकेशान्ते त्रैलोक्यप्रवरास्त्रियः तास्त्वं परिचरिष्यन्ति श्रियम् अप्सरसो यथा यानि वैश्रवणे शुभ्रू रत्नानि च धनानि च तानि लोकांश्च शुश्रोणि मां च पुङ्क्ष्व यथा सुखम् न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यस्तेजसा यशसापि वा नेक्स्ट 2 श्लोकास् कल्यताम् पिब विहर रमस्व पुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि ललललने यथा सुगं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि इति श्रीमद् रामायणे सुन्दरकाण्डे 20 सर्गः।